या अनन्तराजाय सर्वस्तोमोतिरात्रमुत्तममहद्भवति सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वम् जयति अग्ने यशस्विन यशसे ममर्पयेन्द्रावते मभजते मिहावः अयम् मूर्धा परमेष्ठे सुवर्चाः सभानामुत्तमश्लोको अस्तु शतम् जेव शरदो वर्धमान इत्यपनकमो भवति शतमिति शतम् दीर्घमायुर्मरुतयेनावर्धयन्ति शतमेनमेव शतात्मानम् भवति शतमनन्तम् भवति शतमैश्वर्यम् भवति शतमिति शतम् दीर्घमायुः आजुर्दा अग्ने हविषो जुषाणो घृतप्रत्येको घृतयो निरेधि घृतम् प्रेत्वा मधुचारुकव्यम् पितेव पुत्रमभिरक्षदा दिवम् सोचिष्टेषो घृतनिर्निक्पावकः सुयज्ञो अग्निर्यजिधाय देवान् घृतप्रत्येको घृतयो निरग्निः घृतैस्तमिद्धो घृतमस्यान्नम् घृतप्रजस्त्वा सरितो वहन्ति घृतम् पिबन् सुजिजायक्षि देवान् आजुर्दा अग्ने हविषो जुषाणः घृतप्रत्येको घृतयो निरेधि घृतम् त्वेत्वा मधुचारुकव्यम् पितेव पुत्रमभिरक्षदा दिवम् इमन्नो न इममिमन्नो यज्ञम् यज्ञम् न इममिमन्नो यज्ञम् नो यज्ञम् यज्ञम् नो न यज्ञम्